समेतं पुण्ययज्ञस्वरूपं अस्मिन् संकल्पिता कोटिसंख्याक विष्णुसहस्रनामपारायणाङ्गत्वेन तद्दशां सहवनाङ्गत्वेन तद्दशां सक्षीरतर्पणपूर्वक संकल्पिता दशावतार महायागाङ्गत्वेन इदौ लक्ष्मीनारायणकुण्डे पूर्णाहुतिं महाहुतिं भोज्यामि नमः महादेवता प्रीत्यर्थम् ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद तमोमिं विश्वतो वृत्वा अत्यरिष्टदशाङ्कुलम् पुरुष एवेदं सर्वभूतो यद्भूतन्यश्च भव्यम् उदामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अदौच्यायाश्च पुरुषः पादोऽस्य विश्वाभूतानि कृपादस्यामृतं दिवि कृपाभूतोदय पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामत् शासनाशने अपि तस्मात् विराटजायत विराजो अधिपुरुषः प्रजातो अध्यक्षत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमनन्वत वसन्तो अस्यासीताज्यम् ग्रीष्मैक्ष्मशरद्भिः सप्तास्या सम्प्रजयः त्रिसप्तसमितकृताः देवायज्ञं तन्वानाः अभद्रं पुरुषं पशुं कं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अहितन्त साध्याशये तस्मात् यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुदुस्तादुच्चक्रे वा यज्ञान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञात् सर्वहुतः वृषस्तामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यज्ञस्तस्मात् जायत तस्मादश्वा अजायन्त एके च भयागतः गावो अजज्ञिरे तस्मात्